नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं स्कंदमहापुराणस्य विषये आलोचनां कुर्मः। इदं स्कंदमहापुराणं भगवान् व्यासदेवः एव व्यरचयत्। स्कंदमहापुराणे स्कंदाः कार्तिकेयः भवति। स्कंदमहापुराणस्य वक्ता कार्तिकेयः अस्ति। मत्स्यमहापुराणानुसारं स्कंदाः तत्पुरुषकल्पे इदं स्कंदमहापुराणम् एव अवोचत्। मत्स्यमहापुराणानुसारं स्कंदमहापुराणे 81,100 श्लोकाः सन्ति। नारदीयमहापुराणानुसारं स्कंदमहापुराणे 81,200 श्लोकाः सन्ति। स्कंद एव महेश्वरमुखात् स्कंदमहापुराणम् अशृणोत् इति वाक्यं शिवमहापुराणे उक्तम् अस्ति। यथा यत्र स्कंदः स्वयं श्रोता वक्ता साक्षात् महेश्वरः तत्तु समाख्यातमेकाशीतिसहस्रकम्। स्कंदमहापुराणं सप्तखण्डेषु विभक्तं वर्तते। स्कंदमहापुराणे सप्तखण्डाः सन्ति। ते च खण्डाः इत्थं भवन्ति। यथा नंबर 1 महेश्वरखण्डाः, नंबर 2 वैष्णवखण्डाः, नंबर 3 ब्रह्मखण्डाः, नंबर 4 काशीखण्डाः, नंबर 5 अवंतिखण्डाः अथवा रेवाखण्डाः, नंबर 6 तापीखण्डाः अथवा नागरखण्डाः, नंबर 7 प्रभासखण्डाः इति। स्कंदमहापुराणस्य महेश्वरखण्डे 174 अध्यायाः वर्तन्ते। स्कंदमहापुराणस्य वैष्णवखण्डे 153 अध्यायाः विद्यन्ते। स्कंदमहापुराणस्य ब्रह्मखण्डे 77 अध्यायाः विद्यन्ते। स्कंदमहापुराणस्य काशीखण्डे 100 अध्यायाः सन्ति। स्कंदमहापुराणस्य अवंतिखण्डे इत्युक्ते रेवाखण्डे 387 अध्यायाः विद्यन्ते। स्कंदमहापुराणस्य तापीखण्डे इत्युक्ते नागरखण्डे 179 अध्यायाः विद्यन्ते। स्कंदमहापुराणस्य प्रभासखण्डे 414 अध्यायाः सन्ति। स्कंदमहापुराणस्य सप्तखण्डान् आहत्य 1484 अध्यायाः भवन्ति। स्कंदमहापुराणं षड्संहितासु विभक्तं वर्तते। स्कंदमहापुराणस्य
षड्संहितानां नामानि इत्थं भवन्ति। तानि यथा नंबर 1 सनत्कुमार संहिता, नंबर 2 सूत संहिता, नंबर 3 शंकर संहिता, नंबर 4 वैष्णव संहिता, नंबर 5 ब्रह्म संहिता, नंबर 6 सौर संहिता इति। स्कंद महापुराणस्य सनत्कुमार संहितायां 36,000 श्लोकाः विद्यन्ते। स्कंद महापुराणस्य सूत संहितायां 6,000 श्लोकाः सन्ति। स्कंद महापुराणस्य शंकर संहितायां 30,000 श्लोकाः विद्यन्ते। स्कंद महापुराणस्य वैष्णव संहितायां 5,000 श्लोकाः सन्ति। स्कंद महापुराणस्य ब्रह्म संहितायां 3,000 श्लोकाः सन्ति। स्कंद महापुराणस्य सौर संहितायां 1,000 श्लोकाः वर्तन्ते। स्कंद महापुराणम् इदं खंडात्मक संहितात्मक भेदाभ्यां द्विविधं विद्यते। नाड़ी जंघ कथा स्कंद महापुराणे कुमारिका खंडे आलोचिता अस्ति। भूमि बराहाख्यानं स्कंद महापुराणे वैष्णव खंडे उक्तं वर्तते। वेंकटाचल महात्म्यं स्कंद महापुराणे वैष्णव खंडे आलोचितम्। कमला श्रीनिवासयोः इत्युक्ते पद्मावती वेंकटेश्वरयोः स्थितिः स्कंद महापुराणे वैष्णव खंडे उक्ता अस्ति। पुरुषोत्तम महात्म्यम् इत्युक्ते श्री जगन्नाथ महात्म्यं स्कंद महापुराणे वैष्णव खंडे आलोचितम्। श्री जगन्नाथस्य रथयात्रा, दोलोत्सवाः, स्नान विधि इत्यादयः विषयाः स्कंद महापुराणे वैष्णव खंडे आलोचिताः सन्ति। पंचभीष्माख्यानं स्कंद महापुराणे वैष्णव खंडे वर्णितम्। ऋषि गालवस्य महत्त्वं स्कंद महापुराणे वैष्णव खंडे उक्तम्। लोहासुराख्यानं स्कंद महापुराणे ब्रह्मखंडे आलोचितम्। राम नाम महात्म्यं स्कंद महापुराणे ब्रह्मखंडे आलोचितम् अस्ति। विंध्य नारद संवादः स्कंद महापुराणे काशीखंडे उक्ताः विद्यते। देवदासी कथा स्कंद महापुराणे काशीखंडे आलोचिता अस्ति। पंचनदोत्पत्तिः स्कंद महापुराणे काशीखंडे आलोचिता। नागपंचमी महिमा स्कंद महापुराणे अवंति खंडे उक्ताः अस्ति। जलेश्वर कथा स्कंद महापुराणे
अवंति खंडे उदिता सवरी चरितम स्कंद महापुराणे अवंति खंडे कथितम वनस्थलेश्वर चरितम स्कंद महापुराणे अवंति खंडे आलोचितम त्रिशंकुचरित वृत्रासुरवध जावाली चरितानि स्कंद महापुराणे नागरखंडे आलोचितानि सन्ति सांबादित्य कथा स्कंद महापुराणे प्रभास खंडे कथिता महिषामर्दिनी कथा इत्युक्ते दुर्गाया कथा स्कंद महापुराणे प्रभास खंडे भणिता वराहस्वामी वृत्तान्तः स्कंद महापुराणे प्रभास खंडे आलोचितः वसिष्ठाश्रम वर्णनम स्कंद महापुराणे प्रभास खंडे कृतम सागर संगम महात्म्यम स्कंद महापुराणे प्रभास खंडे आलोचितम सूत संहितायां शिवस्य वैदिक तांत्रिक महत्वं च विद्येते सूत संहिता चतुर्षु खंडेषु विभक्ता अस्ति सूत संहितायाः चत्वारः खंडाः इत्थं भवन्ति ते च खंडाः यथा नंबर 1 ज्ञान योग खंडाः नंबर 2 मुक्ति खंडाः नंबर 3 शिव महात्म्य खंडाः नंबर 4 वैभव खंडाः इति सूत संहितायाः ज्ञान योग खंडे हठयोग विषयाः आलोचिताः सन्ति सूत संहितायाः वैभव खंडे ब्रह्मगीता अस्ति मिताक्षर कल्पतरु ग्रंथौ स्कंद महापुराणात् श्लोकान् उद्धारम् अकुरुताम् स्कंद महापुराणस्य रचनाकालः विक्रमपूर्व सप्तम शतकात् पूर्वमेव भवति श्री जगन्नाथ मंदिरस्य जीर्णोद्धारः एकादश शताब्द्याम् अभूत् इत्युक्ते 11th सेंचुरी मध्ये अभवत् स्कंद महापुराण दृष्ट्या श्री जगन्नाथ देवस्य वर्णना वेदोपनिषदि अभूत् यथा अदो यद्दारु प्लवते सिंधो पारे रपौरुषयम् इति ऋग्वेदे अपानिपादौ जवनो गृहीता इति श्वेताश्वेतर उपनिषदि इदं स्कंद महापुराणं लघु महाभारतम् इति वदन्ति यतो हि महाभारते एकलक्ष्यात्मक श्लोकाः विद्यन्ते तथैव एतस्मिन्नेव स्कंद महापुराणे 81,100 श्लोकाः 81,200 श्लोकाः सन्ति इति कारणात् सर्वे पौराणिकाः इदं स्कंद महापुराणं लघु महाभारतम् इति नाम्ना
वदन्ति। अद्य स्कन्दमहापुराणस्य विषये वयम् आलोचनां कृतवन्तः। श्वः वराहमहापुराणस्य विषये आलोचनां विधास्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।